सर्वतमामदाः एतक्षरमनिर्देशम् अव्यक्तं पर्युपासते प्रथमचिन्तं च कूटस्थमचलं ध्रुवं सन्नियम्येन्द्रियग्रामं सर्वत्र समबुद्धयः ते प्राप्नुवन्ति मामेव सर्वभूतैते रताः क्लेशोऽधिकतरस्तेषाम् अव्यक्तासक्तचेतसाम् अव्यक्ता हि गतिर्दुःखं देहवद्भिरवाप्यते ये तु सर्वाणि कर्माणि मयि सन्न्यस्य मत्पराः अनन्येनैव योगेन मां ध्यायन्त उपासते मृत्युसंसारसागरात् भवामि न चिरात् पार्थ मय्यावेशितचेतसां मय्येव मनः आधस्व मयि बुद्धिं निवेशय निवसिष्यसि मय्येव अथ चित्तं न संशयः अतचित्तं समाधातुं न शक्नोषि मयि स्थिरम् अभ्यासयोगेन ततः मां जातुं धनञ्जय अभ्यासेकसमर्थोऽसि मत्कर्म परमो भव मदर्थमपि कर्माणि कुर्वन् सिद्धिमवाप्स्यसि अचेतनप्रसक्तोऽसि कर्तुं मद्योगमाश्रितः सर्वकर्मफलत्यागं कर्तुमेतत्त्ववान् अभ्यासात् ज्ञानाध्यानं विशिष्यते ज्ञानात् कर्मफलत्यागं तत्सान्तिरनन्तरम् अद्वेषः सर्वभूतानां मैत्रः करुण एव च निर्ममो निरहङ्कारः समदुःखसुखक्षमे सन्तुष्टो सततं योगी यतात्मा दृढनिश्चयः मय्यर्पितमनो बुद्धिः मद्भक्तस्य मे प्रियः यस्मान्नोदिजते लोकाल्लो नोदिजते च यः अशामशमयुक्तैः च मे प्रियः शुचिर्दक्षः उदासीनो गतव्यतः परित्यागी यो मद्भक्तस्य मे प्रियः यो न शोचति न काङ्क्षति शुभपरित्यागी यो मन्मनस्य मे प्रियः मित्रे च तदा मानापमानयोः तयोष्णसुखदुःखे समसङ्गविवर्जितः तुल्यनिन्दास्तुर्मौनी सन्तुष्टो येन केनचित् अनिकेतस्थिरमतिः मुक्तिमान्यस्य नरः ये तु सर्वाणि उपासते मे प्रियः ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे भक्तियोगो नाम द्वादशोऽध्यायः ब्रह्मपरित्यज्य मामेकं शरणं जलसरस्वदेव चारुमण्डलं देवकी सुपुत्राय देवदेवोत्तम भावजात गुरुवराय भव्यमङ्गलं पुण्डरीकाक्षाय पूर्णचन्द्रवदनाय अखण्डवाहन अतुलमङ्गलं विमलरूपाय विदितवेदान्तवेद सुमुखचित्तकामिकाय शुभ्रमङ्गलं रामदासाय हृदयकमलवासाय स्वामी भद्रगिरिवराय सर्वमङ्गलं रामचन्द्राय जनकराज मनोहराय मामका